ओम श्री नारायण हृदय स्तोत्रम विनियोगः। ओम अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गव ऋषिः अनुष्टुप् छन्दः श्री लक्ष्मी नारायणो देवता श्री लक्ष्मी नारायण प्रीत्यर्थम जपे विनियोगः। ध्यानम् उद्ददादित्य संगाक्षं पीतवाससमुच्युतं शंखचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षन् नारायण नमोस्तुते। नारायणाद्विधिर्जातो जातो नारायणोच्छिवः जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणं तेजस् चंद्रो नारायणं वः वहिर्नारायणः साक्षन् नारायण नमोस्तुते। नारायण उपास्यः स्याद् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखम् सर्वनारायणः शुद्धो नारायण नमोस्तुते। नारायणत्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण शैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनामहमेकार्यो दयालूनां त्वमग्रणी दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाप्यहं न सृष्टचेन्न स्यात्तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य व्रथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यत् सर्वतः। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात्।
नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणः पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदं जपेत् पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत् एवं मध्ये द्विवारेण जपे लक्ष्मीहृदं हि तत् लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् संकलितं शुभं स सर्वकाममवाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् शुधिः यत्रेतत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालान्यासेत् सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् शुधिः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् शुधिः गोपनाथ साधनाल्लोके धन्यो भवति तत्त्ववित् नारायणहृदं नित्यं नारायण नमोऽस्तु ते उद्ददादित्यसङ्गाक्षं पीतवाससमुच्युतं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम् ॐ नमो भगवते नारायणाय श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तु ते नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षन् नारायण नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणोच्छिवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणं तेजश्चन्द्रो नारायणं वः वहिर्नारायणः साक्षन् नारायण नमोऽस्तु ते नारायण उपास्यः स्याद् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते नारायणत्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्वं मम सौख्यप्रदो भव त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण शैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो पापिनामहमेकार्यो दयालूनां त्वमग्रणी दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाप्यहं न सृष्टचेन्न स्यात्तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्र पाप्येभ्यस्त्राता मे जगतीतले
त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या च गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यत् सर्वतः। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणः पुनः। पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदं जपेत्। पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदं हि तत् लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं। तद्वज्जपादिकं कुर्यादेतत् संकलितं शुभं स सर्वकाममवाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् शुधिः। यत्रेतत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालान्यासेत् सदा। लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् शुधिः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् शुधिः। गोपनाथ साधनाल्लोके धन्यो भवति तत्त्ववित्। नारायणहृदं नित्यं नारायण नमोऽस्तु ते। उद्ददादित्यसङ्गाक्षं पीतवाससमुच्युतं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ॐ नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः। नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः। नारायणः परो ध्याता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्याता नारायणः परः। नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायण परो बोधो विद्या नारायणः परा। विश्वं नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणोच्छिवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणं तेजश्चन्द्रो नारायणं वः। वहिर्नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायण उपास्यः स्याद् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं। सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणत्वमेवासि नारायण हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं। नानोपासनमार्गाणां भावकृद्भावबोधकः। भावकृद्भावभूतस्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण शैव सर्वार्थकारिणी। त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय।
न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो पापिनामहमेकार्यो दयालूनां त्वमग्रणी दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाप्यहं न सृष्टचेन्न स्यात्तव दयालुता आमयो वा न सृष्टश्चेदौषध्य व्रथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव सर्वं मम देव प्रार्थनादशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यत् सर्वतः एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदं जपेत् पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत् एवं मध्ये द्विवारेण जपे लक्ष्मीहृदं हि तत् लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् संकलितं शुभं स सर्वकाममवाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रेतत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालान्यासेत् सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनाथ साधनाल्लोके धन्यो भवति तत्त्ववित् नारायणहृदं नित्यं नारायण नमोऽस्तु ते।